अखण्डमण्डलाकारं व्याप्तं येन चराचरं तत्पदं दर्शितं येन तस्मै श्रीगुरवे नमः। नमो वेंकटेशाय। अखिलांडकोटि ब्रह्मांड नायक भगवान वेंकटेश जी के चरणों में साष्टांग प्रणाम करते हुए SVBC प्रत्यक्ष प्रसारण के माध्यम से आज हम शुक्ल यजुर्वेद माध्यन्दिन शाखा का पारायण प्रारंभ करने जा रहे हैं। आप सभी भक्तों का हार्दिक अभिनंदन है। ओम श्री गणेशाय नमः। श्री सरस्वत्यै नमः। श्री वेदपुरुषाय नमः। श्री गुरुभ्यो नमः। श्रीमद्योगीश्वर याज्ञवल्क्याय नमः। श्री सविता सूर्यनारायणाय नमः। वक्रतुंड महाकाय सूर्यकोटि समप्रभा निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। गणनाथ सरस्वती रवि शुक्र बृहस्पति पंचैतान् संस्मरे नित्यं वेदवाणीं प्रवर्तयेत्। गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः। गुरुः साक्षात् परब्रह्म तस्मै श्रीगुरवे नमः। अयस्य पीतवर्णस्य यजुर्वेदोक्षसूत्रधृक् वामे कुलशपाणिस्तु भूतितो मङ्गलप्रदः। प्रणवं प्रयुञ्जीत व्याहृति सदनन्तरं सावित्रीं जानुपूर्वेण ततो वेदान् समारभेत्। वेदशिवो शिवो वेदो वेदाध्यायी सदाशिवः। तस्मात् सर्वप्रयत्नेन वेदमेव सदा पठेत्। देवदेवोत्तम देवता सार्वभौमः अखिलाण्डकोटि ब्रह्माण्ड नायक ऋषिगणवन्द्य सच्चिदानन्दात्मने यजुर्वेद प्रिय शुक्ल यजुर्वेद माध्यन्दिन शाखा सेवामवधारय। हरिः ॐ वा गणानान्त्वा गणपतिग्गो हवामहे प्रियाणान्त्वा प्रियपतिग्गो हवामहे निधीनान्त्वा निधिपतिग्गो हवामहे वसो मम आहमजानि गर्भधमत्वमजा श्रीगर्भधम्मा पावकानः सरस्वती वाजे भृर्वाजिनीवती जज्ञं वशुलिया वसुः। ॐ गाव उपावतावतं मही जज्ञस्यारप्सुदा उभाकर्णा हिरण्यया काव्ययो राजाने भुकृत्वा दक्षस्य दुरोणे ऋषादसा सदस्थ दैव्या वधवर्जो आगतग्गो रथेन सूर्जतवाचा मध्वाजज्ञो समञ्जाते तं वरतनाथायं देनः तिरश्चीनो
विततो रश्मिरेखा माधः स्विदासी गुवारि स्विदासी रेतोधा आसन् महिमा न आसन् स्वाधा अवस्था प्रयतिः परस्तात् आरोदसी अप्रेणादास्वं महञ्जातञ्जदे नमपसो अधारयन्ना सो अध्वराय परिणीयते कविरतियो नब्बाजसादये जनो हितः उक्ते भृद्भृतरहन्तमाजामन्दानाचिदा गिरा आङ्गुखैरा विवासतः उपनः सूनवो गिरः शृण्वन्तवामृतस्याजे सुमृडीका भवन्तु नः ब्रह्माणि मे मतयः शग्गो सुतासः शुभम ईयर्तिपराभृतो मे अद्रिः आशासते परतिहर्जन्त्युक्थे माहरिर्बहतस्तानो अच्छा अनुत्तमाते मघवन्नगिर्नुर्नवावा अस्ति देवता विदानः न जायमानो न शते न जातो जानिकार्किया क्रीडो हि परावृद्धा तदिदास भुवने कुज्येष्ठन् जातो जज्ञ उग्रस्वेखनिम्मणः सदियो जज्ञानो निरीणा त्रिशतरूनानुयं विषवे मदन्ति उमाः इमा उत वा पूर्वसो गिरो वर्धन्तु जामम पावकवर्णाः शुचयो विपश्चितो विस्तोमैरानुगता जस्यायं विश्व आर्जो दासः शेवाधिपा हरिः क्लीरश्चिदर्जेरुषमे पावीरवितुभियेत्सो अजयते रायिः आयज्ञो सहस्राम्रेकिभिः सहस्रेताः सामुदर इव पपराते सतियाः सो अस्या महिमा ग्रेणेशावो जतिने कुपिपरा राज्ये आरब्धेभिः साविताः पायो विष्णुवग्गो शिवेभिरदिया परिपाहिनो गायम्मा हिरण्यजिह्वाः सुवितायानव्यासे रक्षामा गिर्नो आगासग्गो स ईशत आनो जज्ञन्ति विस्प्रेशं वायो जाहि सुमन्नमाभिः अन्तः पवित्र उपार्शरीणा नो यज्ञो शुकरो आयामिते इन्द्रवायु सुसन्दरेषासु हवे हवामहे जघानः सर्व इज्जनो नमीवाः सङ्गमे सुमना असदा रेधायित्था सामर्थ्याः शशमे देवतातये जो नूनं मितरा वरुण वाविष्टाय आचकरे हव्याधातये आयातामुपभूगतं मधवः पीबतामश्विना दुग्धं पायोब्रेकाणा जेन्या वसुमानो मर्दिष्टमागतम्
परैतु ब्रह्माणस्पातिः परा देव्येतु सूर्येता अच्छावीरन्नर्जम् पङ्क्तिराधसन् देवाजदिन्यन्नायन्तु नः चन्द्रमा अप्सुवन्तरासु पर्णो धावते दिवि रायिम् विषङ्गम् बहुलम् कुरुस्प्रेहग्गो हरिरेति कानिकराजता देवन् देवम् वो वसे देवन् देवमभिष्टाये देवन् देवग्रो हुवे मब्बाजसातये गृह्णन्तो देव्या धिया दिवि पृष्टो आरोचताग्निर्वैश्व नारो बृहन्ना श्माया वृधान ओजसा चनो हितो ज्योतिषा बाधते तमः इन्द्राग्नि अपादियम् पूर्वागात्पद्वतीभ्यः हितुवीशिरो जिह्वायाम् भावादच्चरणो शतपादान्यकरामीत देवासो हि क्षमामानवे सामन्यवो विश्वे सागग्गो सरातयः तेनो अदियते अपरन्तु चेतुनो भवन्तु बलिवो विदः अपाधमदभिषस्तिरसस्तिहातेन्द्रो द्युम्या भवता देवास्त इन्द्रसखियाय जेमिरे बृहद्भानो मारुतगण प्रव इन्द्राय बृहते मारुतो ब्रह्मार्चत वृतरग्गो हनतिवृतराः शातकरातुर्वज्रेण शातापर्वणा अस्येदिन्द्रो भावेधे वृष्ण्यग्गो शावो मादे सूतस्य विष्णावि अधियातामस्यामहिमानामायवो नुष्टुवन्ति पूर्वथा इमा उत वाजस्या यामयज्ञो सहस्रमूर्ध्व ऊगुणाः हरिः ॐ जाग्रतो दूरमुरैति दैवन् तादो सुप्तस्या तथैवैति दूरङ्गमन् ज्योतिखान् ज्योतिरेकन्तन्मे मनः शिवसङ्कल्पमस्तु येन कर्माण्यपसो मणिखिणो जदने गृह्णवन्ति विदधे खुधीराः जदपूर्वम् द्रक्ष्यमन्तः प्रजानान्तन्मे मनः शिवसङ्कल्पमस्तु यत्प्रज्ञानमुत चेतो हृतिश्चाज्यो तिरन्तारामृतम् प्रजासु यस्मान्न हरेते किञ्चन कर्म क्रियते तन्मे मनः शिवसङ्कल्पमस्तु जेनेरम् भूतम् भुवनम् भाविति यत्परिगृहीतामृतेन सर्वम् जेन यज्ञस्तायते सप्ताहोता तन्मे मनः शिवसङ्कल्पमस्तु यस्मिन् ऋचः समाजजुगुहे यस्मिन् प्रतिष्ठिता रथनाभाविवाराः यस्मिंश्चित्तज्ञो सर्वमोदम् प्रजानान्तन्मे
सङ्कल्पमस्तु सुखारातिर्श्वानिवाजन्मानुखियान्ने नीयते भीषोभिर्वाजिन इव हृत्प्रातिष्ठन् जादाजीरन् जाविष्ठन् तन्मे मानः शिवसङ्कल्पमस्तु ऋतुन्नस्तोऽहम् आहो धर्माणन्ताविखिम्मा जसियत्रितोऽभ्यो जासा भृतरम् विपर्वामर्धायात अन्विदानुमते त्वम् मन्या सैषञ्जानस्कृति पृथ्वे दक्षायानो हेनुपराण आयुग्मुखितारिखाः अनुनोद्यानुमतिर्जन्यन् देवे खुमन्याताम् अग्निश्च हव्यावाहनो भवतन्दा शुखे मायाः सीनीवाली प्रेतुष्टुके जा देवानामासि सुवासा जुगस्वाहव्यामाहुतम् प्राजान् देवी दिढ्ढिनाः पञ्चानद्याः सारस्वती मापीयन्ति ससरोदसाः सारस्वती तु पञ्चधासु देशे भावत्सारिता त्वामगने प्रथमो अङ्गिरा हृद्देवो देवानामभवः शिवः सखा तावपरते कावायो विद्यमानापासो जायन्तामरुतो भ्राजा दृष्टायाः त्वन्नो अग्ने तव देवापायोभिर्मघो नो रक्षातन्नवस्त्रबन्ध्या त्रातातो कस्यातानाये गावामस्यानि मे खड्गो रक्षामाणस्तवव्रते उत्तानायामावभरा चिकित्वान् सद्यः परावीतावरेखाणन् जाजाना आरुखस्तूपोरुषादस्यापा ज ईडायास्पुतरो वायुने जानिष्टा ईडायास्तवापादे वायन्नाभा पृथिव्या अधि जातवेदो निधिमज्जगने हव्याय वोढावे प्रमन्महे शावासाना याशोखामाङ्गोखं निर्वाणसे अंगिरस्वाता सुवृत्तिभिस्तुवतर्गलियायार्चा मार्कन्नारे विश्रुताय प्रभो माहे माहे नमो भारतवामाङ्गोक्ष्यज्ञो शवसानाय सामा जेनानाः पूर्वे पितरः पादज्ञा अर्चन्तो अंगिरसोगा अविन्दन्ना इच्छन्ति तवा सौम्यासः सखायाः सुन्नवन्ति सोमन् दधाति पराया गोसि तितिक्षन्ते अभिषस्तिञ्जनानामिन्दरत्वाला कश्चन हि पराकेताः न ते दूरे परमाचिद्राजा गुसियातु पराया हि हरिवो हरिभ्याम् स्थिराय वृषणे सावाना क्रेते माजुक्ताग्रावा
सुप्रेताना सुपरिगुसवारेखामप्सां व्रेदानसिया गोपाम्मा भरे गोजागो सुक्षितिगो सुसरावा सञ्जायन्तन्तवा मानो माजे मा सोमा सोमो धेनुगो सोमो अर्वन्तमाशुगो सोमो वीरं कर्मण्यं ददाति साधन्यं विदति यज्ञो सभेयं पीतश्रवणञ्जो दादा साधुस्मै त्वमीमा ओघादीः सोमविश्वास्त्वमापो आजनयस्वङ्गाः त्वमातदन्थोर्वन्तरिक्षन्तवञ्ज्योतिकाव्यतमो वावर्थ देवेन नो मनसा देवसो मरायो भागगो सहसा वन्नभियुध्या मात्वातनदीशिखे वीर्जस्यो भायेभ्यः प्राचिकित्सागाविष्टौ अष्टौ व्यखियत्काकुभाः पृथिव्या स्त्रीधन्वाजो जना सप्ता सिन्धून्ना हिरण्याक्षः सविता देव आगाद्यर्नादाशुखे वर्जाणि हिरण्यपाणिः सविता विचरेखणिरुभेद्या वा पृथिवी अन्तरीयते अपामीवां बाधते वेति सूर्यमभिकृष्णे नारजसाद्यां रेणोति हिरण्यहस्तो असुरः सुनीताः सुमृडीकाः स्ववाजात्वर्वाङ्गा अपसे धन्रक्षसो जातु धानानस्थाद्देवाः प्रतिदोखं रेणानः जेते पन्थाः सविताः पूर्व्यासो रेणवः सुकृता अन्तरिक्षे तेभिर्नो अधियापाथिभिः सुगेभिरक्षा च नो अधितब्रूहि देवा उभापिबतमश्विनो भानः शर्म यच्छतम् आविद्रियाभिरूतिभिः अपनस्वातिमश्विना वाचामसमे रेतन्नो दसरा पुरेखाणामनीकाम्मा अतियूत्ये वासे निह्वाये वाम्रेधे च नो भवतं वाजसातौ द्युभिरक्तुभिः परिपातमस्मा नारिष्टेभिरश्विना सौभाग्येभिः तन्नो मितरो वरुणो मामहन्ता मदितिः सिन्धुः पृथिवी उतद्यौः आकृष्णेन राजसा वर्तमानो निवेशयन्नमृतं मर्त्यञ्च हिरण्यायेन सविता रथेन देवो जातिभुवनानि पश्यन् आरात्रिपार्थिवग्गो राजः पितुर्परायिधामभिः दिवः सदा गोसि बृहति वितिष्ठ स आत्वेखं वर्तते तमः
ऊखस्तच्युतरामा भारासमभ्यम् पाजिनीवाति जेनातो कञ्चातानयञ्चाधामाहे परातारग्निम् परातारिन्द्ररग्गो हवामहे परातर्मितरा वरुणा परातार्षवीना परातर्भागम् पूर्खाणम् ब्रह्माणसपातिम् पराताः सोमामुतारुदरग्गो हुवेम परातर्जितम् भागामुगरग्गो हुवेमब्बायम् पुतरामादितेर्जोऽभिधर्ता आधरश्चिदियम् मन्यामानस्तुरश्चिदराजा चिदियम् भागम् भक्षित्याः भागपराणे तर्भागा सतियाराधो भागे मान्देयामुदवा ददन्नाः भागपरानो जानयागो भीरशवैर्भागपरान्रेवन्ताः स्यामा उतेदानीम् भागवन्ताः स्यामोतपरापितवा उतामध्ये अन्नाम्मा उतोदिता माघवन् सूर्यसि अव्वायन् देवानाग्गो सुमतौ स्यामा भाग एव भागवा अस्तु देवास्तेन वायम् भागवन्तः स्यामा तन्तवा भागा सर्व इज्जो हावीति सानो भागापुर एता भवेह सामध्वारायो खासो नामन्तादाधिकरावे वाशुचाये पादाय अर्वाचीनम् वासुविदम् भगन्नो रथमिवाश्वा वाजिन आवहन्तु अश्वावतीर्गोमतीर्न उखासो वीरवतीः सदा मुच्छन्तु भद्राः घ्रेतन्दुहाना विश्वतः प्रापीता जूयम् पात स्वस्तिभिः सदानः ऊखन्तावभराते वायन्नारिखिये मकदाचन स्तोतारस्त इह स्मासि पानस्वाथाः पारिपातिम् वाचस्यागामे नाग्रेतो अभियानाडर्कम् सानोरासच्छोरुदश्चन्द्राग्रा धियन्धियग्गो सीखदाति परापूखा त्रीणि पादाव्यचकरामे विष्णुर्गोपा आदाभ्यः अदो धर्माणि धारयन् तद्विपरासो विपन्यावो जाग्रेवाग्मुसाः सामिन्धते विष्णोर्जत्पारामम् पदम् घ्रेतावती भुवनान् मा विसर्योर्वि पृथिवी माधुदुग्धे सुपेशसा द्यावा पृथिवी वरुणस्य धर्माणा विकमिते आजारे भूरिरेतसा जेनाः सापतना आपाते भवन्त्रिन्द्राग्निभ्यामवाबाधा माहेतान्ना वसवोरुदरा आदित्या उपारिस्प्रेषम् मोघ्रञ्चेत्ता रामाधिराजामकरन्ना आनासृयात्रिभिरेकादशैरिह देवे विर्जातम् मधु
रूपेयामश्विना प्रायुस्तादृशन्नीरापाग्गुसि वृक्षातग्गु सेधातन्दुवेखो भावतग्गु सचा भुवा एकावस्तोमो मारुत इयङ्गिर्मन्दार्जस्यामान्यस्याकारो एकाजासिष्टतन्वे वयां विद्यामेघं व्रजनञ्जीरदानुं सहस्तोमाः सह छन्दस आवृतः सह परमा रेखायाः सप्तदैव्याः पूर्वेगां पन्थामानुदृश्या धीरा अन्नवालेभिर्रतियो नारश्मीन्ना आयुक्यं वर्चसि यज्ञरायस्वोघमोद्भिदम् इदग्गो हिरण्यं वर्चस्वच्चैतराय विशतादुमाम्मा नातरक्षाग्गोषि नापिशाचास्तरन्ति देवानामोजाः प्रथमजग्गुश्चेतात जो विवर्तिदाक्षायाणग्गो हिरण्यग्गो स देवे खुग्रेणुते दीर्घमायुः समानुख्ये खुग्रेणुते दीर्घमायुः जदावधनन्दाक्षायणा हिरण्यग्गो शतानीकायसु मानस्यमानाः तन्नम आवधनामि शतशारदाय युगमाञ्जरदष्टिर्जथा सम्मा उत नो हिर्बुध्न्याः श्रेणोत्वज एकापात् पृथिवी समुद्राः विश्वे देवा रेता वृधो भुवनास्तुतामन्तराः कविशस्ता अवन्तु इमा गिरा आदित्येभ्यो घृतसनोः सानाद्राजभ्यो जुह्वाजुहोमि श्रेणोतु मितरो अर्जमा भगो नस्तु विजातो वरुणो दक्षो अग्गोषाः सप्त अरेकायाः प्रतिहिताः शरीरे सप्त रक्षन्ति सदामप्रमादम् सप्तापाः स्वपातो लोकामि युस्तत्र जागरेतो अस्वप्नादौ सतरासादौ च देवौ उत्तिष्ठ ब्रह्माणस्पते देवायन्तस्तुवे माहे उपपरायन्तु मारुताः सुदानव इन्द्रपराशुर्भवा स च प्राणूनं ब्रह्माणस्पतिं मन्तरं वादति युक्त्यम् यस्मिन्निन्द्रो वरुणो मितरो अर्जामा देवा ओकाग्गुंसि चक्रीरे ब्रह्माणस्पते त्वामसि याजन्त सूक्तस्या बोधितनयञ्च जिन्नवा विश्वन्तरभद्रं जागावन्ति देवा बृहद्वादेवद्विरथे सुवीराः ज इमा विश्वकर्मा जो नः पीतान्नापतेन्नस्यानो देहि हरिः ॐ अपेदो जन्तुपणयो सुम्मना देवपीयवः अस्या लोकाः सुतावतः द्युः
निर्व्यक्तम् जामो ददातु वासा नामस्मै सविता ते शरीरेभ्यः पृथिव्याम् लोकमिच्छतु तस्मै जुजयन्तामुसरियाः वायुः पुनातु सविता पुनातु अग्निर्भ्राजसा सूर्यस्य वर्चसा विमुच्यन्तामुसरियाः अश्वत्थेवो निखादनम् पर्णेवो वसतिक्रेता गोभाज इत्किला सथजत्स नवथ पूरुखम् सविता ते शरीराणि मातुरुपस्थ आवपतु तस्मै पृथिवी सम्भव प्रजापतौ त्वा देवताय मुपोदके लोके निदधाम्यसौ अपनाशो शुचदघम् परम् मृत्यो अनुपरे हि पन्थाञ्जस्ते अन्य इतरो देवयानाथ चक्षुखमाते शृण्वते ते ब्रवीमिमानः प्रजागुरीरिको मोतवीरान्न शम्बातः षड्गो हि ते गृणिः शन्ते भवन्तु विष्टकाः शन्ते भवन्तु वग्नायाः पार्थिवासो मात्वाभिषु शुचन्न कल्पन्तान्ते दिशस्तुभ्यमापाः शिवतमास्तुभ्यम् भवन्तु सिन्धवः अन्तरिक्षगो शिवन्तुभ्यम् कल्पन्तान्ते दिशः सर्वाः अश्मन्नवतीरीयते सग्गो रावद्वामुत्तिष्ठत परातारता सखायाः अतराजहीमो शिवाजे असञ्जीवान्वयमुत्तरे माभिवाजान्ना अपाघमपाकिल्विघमपाकृतियामपोरपः अपामार्गत्वामसमादापादुः ख्वप्न्यग्गो सुवा सुमित्रियान आप ओघायाः सन्तु दुर्मित्रियास्तस्मै सन्तु जोऽस्मान्द्वेष्टिजञ्च वयन्तु विघमाः अनड्वाः मन्वारभामहे सौरभे यज्ञुसवस्ताये स न इन्द्र इव देवेभ्यो बह्निः सन्तारणो भव उद्वायन्तमसपारिसवाः पश्यन्त उत्तरम् देवं देवतरा सूर्यमगन्मज्योतिरुत्तमम् इमं जीवेभ्यः परिधिं ददामि मयिखान्नुगादपरो अर्थमेतम् शतं जीवन्तु शरदः पुरुचिरन्तर्मृत्युम् दधतां पर्वतेन अग्न आयु गोपी पवस आसुवोर्जमि कञ्चनः आरेवादस्वादुच्छूनाम् आयुक्मानगने हविखा वृधानो घृतपरातीको घृतायो निरेधि घृतं पीत्वा मधुचारुगव्यं पीते वा पुत्रमभिरक्षत
धीमान् स्वाहा परिमेदा माने खाता परजगनी महरे खाता देवे खवकरात शरावाः का इमां आदाधारे खाति कृपयादामग्निं पराहिणो मिदूरञ्जमाराज्यं गच्छातो रिपरावाः इहैवायामि तारो जाता वेदा देवेभ्यो हवियं वहत् पराजानन्ना वहब्वा पाञ्जाता वेदाः पितृभ्यो जतरैनान्वेत्थानि तान् परागे मेधसः कुल्या उपादान् श्रावन्तु सतिया एकामाशिखः सन्नामन्ता गुसवाः शियोना पृथिविनो भवान् रक्षाराणि वेशानि गच्छानाः शर्मास परताः आपनाः सोऽसुषादहम् अस्मात्त्वमधिजातो सित्वादायञ्जायताम् पुनः असौ स्वर्गाय लोकाय स्वाहा हरिः ॐ रेचं वाचं प्रापद्ये मानो जाजुः प्रापद्ये सामपराणं प्रापद्ये चक्षुः श्रोत्रं प्रापद्ये वागोजः साहौजो माय प्राणापानौ जन्मे छिदरं चक्षुखो हृदयसि यामानसो वाति तृण्णं बृहस्पतिर्मे तद्दधातु शन्नो भवतु भुवनस्य यजस्पतिः भूर्भुवः स्वाहा चितरा आभुवदूति सदा वृषः सखा काया साधिष्ठाया वृता कस्तवा सतियो मादानां मग्गो हिष्ठो मत्सदन्धसः दृढाचिदारुजेब्बासु अभिगुणाः सखीनामाविता चरित्रेणाम्ब शतं भवास्यूतिभिः कायात्वन्न ऊर्त्या विप्रामन्दसे प्रेखन्ना कायास्तोत्रभ्य आभर इन्द्रो विश्वस्य राजति शन्नो अस्तु द्विपादे शञ्चातुपपादे शन्नो मित्राः संवरुणाः शन्नो भवतु वर्जामा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुरुक्रमाः शन्नो बाधाः पवताग्गुशन्नस्तपतु सूर्यः शन्नः कानिकरादद्देवाः पर्जन्यो अभिवरेखतु आहानिशं भवन्तु नः षड्गो रात्रिः प्रतिधीयताम् शन्न इन्द्राग्नि भवतामवोभिः शन्न इन्द्रा वरुणा रातमपिया शन्न इन्द्रा पूगणा वाजसातौ समिन्द्रा सोमा सुरिता यशञ्जोः शन्नो देवीराभिष्टाय आपो भवन्तु पीतये शन्नो
जोराभिश्रावन्तु नः स्यो न पृथिवीनो भव निरक्षरानिवेशानि गच्छानः शर्मा सपरथाः आपो हिष्ठा मायो भुवस्तान ऊर्जे ददातना महेरणाय चक्षसे जो वः शिवतमो रासस्तस्याभा जयते हनः उषतीरिव मातरः तस्मा अरङ्गमामवोजसि यक्षाय यजिन्नवथा आपो जनयथा च नः द्यौः शान्तिरन्तरिक्षगो शान्तिः पृथिवी शान्तिरापः शान्तिरोगदयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वज्ञो शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि धृते दृग्गो हमामितरस्यामा चक्षुः सर्वाणि भूतानि समीक्षन्ताम् मितरस्याहं चक्षुः सर्वाणि भूतानि समीक्षे मितरस्य चक्षुः समीक्षामहे धृते दृग्गो हमा ज्योक्ते सन्दर्शि जिह्व्या संज्योक्ते सन्दर्शि जिह्व्या सम्मा नमस्ते हरसे शोचिके नमस्ते अस्तवर्चिके अन्यास्ते असमत्तपन्तु हेतयः पावको असमभियज्ञो शिवो भव नमस्ते अस्तुभ्युते नमस्ते स्तनयितनावे नमस्ते भगवन्नस्तु जातः स्वः समीहसे जतो यतः समीहसे ततो नो अभयं कुरु शन्नः कुर्प्रजाभ्यो भयन्नः पशुभ्यः सुमित्रिया न आप ओघदयः सन्तु दुर्मित्रियास्तस्मै सन्तु जोऽस्मान्द्वेष्टिजञ्चभयन् द्विगमाः तच्चक्षुर्देवाहितं पुरस्ताच्छुकरमुच्चरत पश्येम शरदः शतं जीवेम शरदः शतज्ञो शृणुयाम शरदः शतं प्रब्रवाम शरदः शतमदीनाः स्याम शरदः शतं भूयश्च शरदः शतात् हरिः ॐ द्यौः शान्तिरन्तरिक्षगो शान्तिः पृथिवी शान्तिरापः शान्तिरोगदयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वज्ञो शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि अजक्षमा प्रार्थना यदक्षरपरभ्रष्टं मात्राहीनं च यद्भवेत्
तत्सर्वं क्षम्यतां देव प्रसीद परमेश्वर श्रियकान्ताय कल्याण निधये निधयेऽर्थिनां श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम् सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् हरिः ओम्। Oh